मा पृच्छतु भोः आगच्छन्तु वयम् एव जयम् प्राप्नुमः तात अन्ते उपायनम् किमपि ददातु प्रथमः प्रश्नः अहम् कन्दुकम् उपरि किमर्थम् साह अधः पतति माया वदतु कन्दुकस्य ग्रहणार्थं तत्र कोऽपि नास्ति अतः अधः पतति समीचीनम् रामः कृष्णस्य अनुजः कृष्णस्य पिता शिवः रामस्य पिता कः गिरिजा वदतु अहो तावदपि न जानाति वा रामस्य पिता दशरथः असमीचीनम् एतस्य अङ्कः नास्ति किमर्थम् तात अहो अहमिदानीं रामायणस्य

नलिण्याः पिता एव जानाति कः अर्थः विस्तरेण वदतु ईषा अपि स्पर्धा नवा भवान् किं ददाति भवान् नलिण्याः पिता अस्ति भवान् एव सुन्दरं उपायनं दास्यति या పంచ ఉత్తరం సమ్యక్వదిష్యతి వది అహం ఏకాం పాంచలికాం పా